नमः संस्कृताय मित्राणि स्वागतम् अस्ति भवतां भवतीनां च सरल संस्कृत संभाषण यूट्यूब दृश्ये वयमिदानीं साम्प्रतं यूजीसी नेट परीक्षायाः सिद्धतां कुर्मः। अद्य 14 इति प्रैक्टिस सेट इत्यस्य अभ्यासं कुर्मः। भवन्तः सर्वे ध्यानेन पश्यन्तु। मित्रों, इससे पूर्व हम लोगों ने 1 से लेकर 50 प्रश्नों का अभ्यास किए थे। आज हम लोग 51 से फिर से प्रारंभ करेंगे। तो 51तमः प्रश्नः वर्तते। भवती प्रश्नं करोतु। कौटिल्यार्थशास्त्रे एतत् वैश्यस्य स्वधर्मो न भवति। एकवारम् उच्चारणं पुनः करोतु। कौटिल्यार्थशास्त्रे एतत् वैश्यस्य स्वधर्मो न भवति। विकल्पः ए इति याजनं शुद्धं वर्तते। 52तमः प्रश्नः अग्रिमम्। याज्ञवल्क्यमते गृहीतवेतनः कर्म त्यजन्। द्विगुणम् आवहेत् इति याज्ञवल्क्यमते गृहीतवेतनः कर्म त्यजन् इति द्विगुणम् आवहेत्। अग्रिमः प्रश्नः। मृत्योर्विरोधे न्यायस्तु बलवान् व्यवहारतः अर्थशास्त्रात् बलवत् इति स्थितिः। याज्ञवल्क्य संहितातः रिक्तस्थानं पूरयत। 53तमः प्रश्नः वर्तते। अस्य प्रश्नस्य उत्तरं वर्तते विकल्पः बि धर्मशास्त्रम्। श्लोकः अपि अस्ति स्मृत्योर्विरोधे न्यायस्तु बलवान् व्यवहारतः अर्थशास्त्रात् तु बलवत् धर्मशास्त्रमिति स्थितिः। तो अर्थशास्त्रात् तु बलवत् धर्मशास्त्रमिति स्थितिः। याज्ञवल्क्य स्मृते व्यवहाराध्यायः 51तमः श्लोकः वर्तते। विकल्पः बि शुद्धमस्ति। अग्रिमः प्रश्नः। मनुसंहितानुसारम् एषु कस्य क्रोधव्यसने गणनं न भवति। दिवा स्वप्नस्य गणनं न भवति। विकल्पः ए शुद्धमस्ति। पैशून्यं साहसं द्रोहः ईर्ष्या सूर्यार्थदूषणं वाग्दण्डनं च पारुष्यं क्रोधजोऽपि मूष्टिकः अर्थात ए विकल्पः इति शुद्धः वर्तते। अग्रिमः प्रश्नः। मनुसंहितातः रिक्तं स्थानं पूरयत। आम्। वेद स्मृतिः सदाचारः स्वस्य च प्रियमात्मनः एतत् चतुर्विधं प्राहुः साक्षात् धर्मस्य लक्षणम्। तो 55तमः यः प्रश्नः अस्ति तस्य उत्तरं सदाचारः इति सी विकल्पः सही शुद्धमस्ति। अग्रिमः प्रश्नः। साहित्यदर्पण मते नीलवर्णः महाकालदैवतः रसः कः भवति। बिभत्सरसः साहित्यदर्पणमते नीलवर्णः महाकालदैवतः रसः भवति। जातुकर्णो पुत्रः भवति। भवभूतिः अस्ति जातुकर्णी पुत्रः। अत्र विकल्पः ए इति शुद्धं भवति। अग्रिमः प्रश्नः। शाकुन्तले दुष्यन्तपुत्रस्य प्रथमं नाम किम् आसीत्। शाकुन्तला दुष्यन्तयोः प्रथमपुत्रस्य नाम सर्वदमनः अस्ति। अतः विकल्पः बी इति शुद्धं वर्तते। साहित्यदर्पणानुसारेण एषु कस्य रूपकमध्ये गणनं न भवति। नाटिकायाः गणनं रूपकमध्ये न भवति। विकल्प बी इति शुद्धं वर्तते। एषु गतिसंज्ञाविधायकं सूत्रं किम् अस्ति। एषु गतिसंज्ञाविधायकसूत्रं उर्याद्विपि डाचश्च इति भवति। अग्रे। अलब्धलाभार्था लब्धपरिरक्षणे इत्यादि विशेषणानि कौटिल्यार्थशास्त्रे का लक्षयन्ते। काम लक्षयन्ति। काम शास्त्रे
अलब्ध लाभार्था लब्ध परिरक्षणी इति विशेषणानि दण्डनीतिं लक्षयन्ति अत्र विकल्प बी इति शुद्धम्। अग्रिमः प्रश्नः 62तमः प्रश्नः करोतु प्रश्नम्। संख्यातार्थेषु ककर्मसु नियुक्ता ये यथा दिष्टम् अर्थं सविशनं वा कुर्युः तान् मात्यान् कुर्वीत कौटिल्यार्थशास्त्रे उल्लिखितम् एतत् मतं भवति। कौटिल्यार्थशास्त्रे आचार्यवरस्य पिशुनस्य मतमस्ति यत् संख्यातार्थेषु कर्मसु नियुक्ता ये यथादिष्टम् अर्थं सविशेषम् इति अर्थात् तान् अमात्यान् कुर्वीत। विकल्पः डी इति शुद्धं वर्तते। 62 का डी। याज्ञवल्क्य मते पैतामहे द्रव्ये अनेक पितृक पुत्राणां भाग विभागः कथं भवति? अनेक पितृकाणां तु पितृतो भागकल्पना याज्ञवल्क्य स्मृतिः व्यवहाराध्यायः 20 अधिक 100तमः श्लोकः अस्ति। तु ए पितृतः इति उक्तमस्ति। मनुमते वैश्यस्य मेखला कीदृशी कार्या? मनुमते वैश्यस्य मेखला शणतान्वती कार्या सी विकल्पः इति शुद्धं वर्तते। मनुमते एतेषां कस्य मात्रा नृपस्य निर्माणे न गृहीता? मनुमते एतेषाम् अस्मिनोः मात्रा नृपस्य निर्माणे न गृहीता अपितु इन्द्रस्य चन्द्रस्य अनिलस्य च मात्रा नृपस्य निर्माणे गृहीता। विकल्पः सी इति शुद्धं वर्तते। नारिकेलफलसंमितः वचः इति कस्य कवेः विषये प्रोक्तम्? नारिकेलफलसंमितः वचः इति कालिदासस्य प्रोक्तम् इति कवेः अस्य कवेः विषये प्रोक्तम्। किन्तु अत्र प्रसिद्ध टीकाकार मल्लिनाथ ने भारवी की रचना की उपमा नारियल के फल से दी है, जो ऊपर से कठोर किंतु अंदर कोमल और सरस होता है। नारिकेल फल संमितम वचु भारवे सपदि तद विभज्यते स्वादयन्तु रसगर्भ निर्भर सारमस्य रसिका यथेरिषि। तो कहने का अर्थ है यहाँ जो है विकल्प आपका भारवी ये सही हो जाएगा। अभी अगले प्रश्न करो। साहित्य दर्पणानुसारेण एतेषु कस्य रूपक मध्ये गणना नास्ति? आचार्य विश्वनाथ प्रणीते साहित्य दर्पणे प्रदत्तेषु रूपकेषु त्रोटकस्य गणना नास्ति एव अपितु त्रोटकं रूपकम् अस्ति। यथा नाटिका त्रोटकम गोष्ठी षट्कम नाट्यरसकम अर्थात विकल्प बी। साहित्य दर्पणे कुन्देन्दु सुन्दरच्छायाः इति कस्य रसस्य वर्णनः भवति? शान्तः समस्थायी भावः उत्तम प्रकृतिर्मतः कुन्देन्दु सुन्दरच्छायः श्रीनारायण दैवतः। तर्हि नारायण इति दैवतः वर्तते। अस्य उत्तरं जीवत् शान्तं। साहित्य दर्पणे शाकल्येन कति प्रकारा लक्षणा प्रोक्ता? साहित्य दर्पणे साकल्येन 80 लक्षणा प्रोक्ता। एकः श्लोकः अस्ति तदेवं लक्षणा भेदाश्चत्वारि सन्मता बुधैः पदवाक्यगतत्वेन प्रत्येकं सा अपि द्विधा। विकल्पः ए इति शुद्धम् अस्ति। 69 69 इत्यस्य विकल्पः ए इति उत्तरं शुद्धम्। साहित्य दर्पणानुसारेण रिक्तं स्थानं पूरयता स्यात् योग्यताकाङ्क्षा सति युक्तः पदोच्चयः। वाक्यं स्यात् योग्यताकाङ्क्षा सति पदोच्चयः। डी विकल्पः शुद्धम्। एषु किं रामायणाश्रितं न भवति? मध्यम व्यायोगः यः वर्तते रामायणाश्रितं न भवति।
पुराणसङ्ख्या प्रतिश्लोकतः रिक्तं स्थानं पूरयत। आम् मद्वयं भवति। मद्वयं व्रत्रयं व चतुष्टयं अनापलि पुष्टानि पुराणानि 72 इत्यस्य विकल्पः सम्पूर्णं विकल्पं वयं सम्पूर्णान् विकल्पान् पश्यामः तदा उत्तरं वदिष्यामः। विकल्प षि इति विकल्प शुद्धं वर्तते। 72 इत्यस्य पुष्यमित्रस्य नाम कस्मिन् लेखे प्राप्यते? पुत्रमित्रस्य नाम पुष्यमित्रस्य नाम धनदेवस्य अयोध्यालेखे सी विकल्पः शुद्धम् अस्ति। रुम्मिन्देयी स्तम्भलेखः कस्यास्ति? आम् रुण्मिदेयी स्तम्भलेखः अशोकस्य अस्ति। विकल्पः इ शुद्धम् अस्ति। आर्कियोलोजिकल् सर्वे आफ् इण्डिया इत्यस्याः संस्थायाः प्रथमो महानिदेशकः कः आसीत्? अलेक्जेण्डर् इति शुद्धमस्ति विकल्पः। तमसा बहुरूपेण वेष्टिता कर्महेतुना अन्तःसंन्यास भवत्येते सुखदुःखसमन्विता इति मनुवचनं केन सम्बद्धम्? इति मनुवचनं स्वदेजेन सम्बद्धम्। अग्रे श्रीमद्भगवद्गीतायां कर्मयोगः कतमोऽध्यायः? आम् श्रीमद्भगवद्गीतायां कर्मयोगः द्वितीयोऽध्यायः। इतोपि ध्यानेन शृण्वन्तु सर्वे। श्रीमद्भगवद्गीता में भगवान ने अपनी प्राप्ति के लिए मुख्य दो मार्ग बतलाए हैं, एक सांख्य योग और दूसरा कर्मयोग, जिसमें से कर्मयोग का वर्णन तृतीय अध्याय में मिलता है। यहाँ विकल्प हो गया एक अध्याय कर्मयोग। अगले एपिग्रेफिया इंडिका इति पत्रिकायाः प्रकाशनं केन प्रारब्धम्? आम् प्रश्न संख्या 78 अस्ति। आम् पुनः वदतु। एपिग्रेफिया इंडिका इति पत्रिकायाः प्रकाशनं केन प्रारब्धम्? जे बजरहेशय महोदयेन विकल्प शी इति शुद्धं वर्तते। सम्यक्। अग्रे चलामः। वदतु। धम्मलिपि नाम कस्य लेखेषु प्राप्यते? सर्वे जानन्ति एव धम्मलिपि नाम धम्मलिपि अर्थात धर्मलिपि नाम अशोकस्य शिलालेखे प्राप्यते। विकल्पः ए इति शुद्धमस्ति। भारतवर्षे दानलेखानाम् उत्कीर्णं बाहुल्येन कस्मिन् धातौ कृतम्? सर्वे जानन्ति एव यत् भारतवर्षे दानलेखानाम् उत्कीर्णनं बाहुल्येन ताम्रधातु कृतमस्ति। विकल्पः शुद्धमस्ति। काव्यस्यात्मा ध्वनिरतिसिद्धान्तः प्रधानता केन प्रतिपादितः? काव्यस्य आत्मा ध्वनिरिति सिद्धान्तः प्रधानतः आनन्दवर्धनेन प्रतिपादितः इति विकल्पः डी शुद्धमस्ति। साहित्यदर्पणानुसारं रसास्वादने को हेतुः? साहित्यदर्पणानुसारं रसास्वादने सत्त्वोद्रेकः हेतु अर्थात विकल्पः शी इति शुद्धम् अस्ति। विना सत्तावोद्रेकः। अग्रे चलामः। वदतु प्रश्न। फललक्षणा निम्नलिखितासु लक्षणासु कस्याः पर्यायाः विद्यते? किं कस्याः पर्यायाय विद्यते। आम् फललक्षणासु प्रयोजनवती लक्षणायाः पर्याया विद्यते अर्थात विकल्पः प्रयोजनवती लक्षणायाः। अखण्डेषु कारणेषु फलावचः इत्यनेन कस्यालङ्कारस्य लक्षणं प्रोक्तम् आचार्यमम्मटेन? विशेषोक्ति खंडेषु कारणेषु फलावच अर्थात
प्रसिद्ध कारणेषु सत्सु अपि कार्यस्य अभव कथनं विशेषोक्ति अलंकार उक्तं च मिलितेषु अपि कारणेषु कार्यस्य कथनं विशेषोक्ति कार्यस्य अकथनं विशेषोक्ति विशेषोक्तिः तु त्रिविधा अनुक्त निमित्ता उक्त निमित्ता अचिन्त्य निमित्ता अतः विकल्पः अत्र सी इति शुद्धम् अस्ति। अग्रे सरामः। स्वच्छ जलवत् सहसैव सर्वत्र वेतस्थिते इत्यादिना काव्यप्रकाशकृता कको गुणो मतः। आम् स्वच्छ जलवत् सहसा एव प्रसाद गुणः सर्वत्र विहितस्थितिः आदिना काव्यप्रकाशकृता को गुणो मतः। विकल्पः शी प्रसाद गुणः। यत् किंचन लोके श्रुतिमेध्यमुज्ज्वलं दर्शनीयं नाट्यशास्त्रे तत् केनोपमीयते। यत् किंचित् लोके शुचिमेध्यम् उज्ज्वलं दर्शनीयं नाट्यशास्त्रे तत् श्रृंगारेण उपमीयते। बी इति विकल्पः शुद्धमस्ति। श्रृंगारेण तर्कसंग्रहानुसारं शीतस्पर्शवत्त्वकस्य लक्षणम्। तर्कसंग्रहानुसारं शीतस्पर्शवत्वं जलस्य लक्षणं शीतस्पर्शवत्यः जिसमें शीत स्पर्श से रहता है उसे जल कहते हैं। इस प्रकार समवायेन शीतस्पर्शवत्वं जलत्वं यही जल का लक्षण है। विकल्प बी इति शुद्धमस्ति। गच्छति पुरः शरीरं धावति पश्चाद् संस्थितं चेतः कस्य उक्तिः इयम्। गच्छति पूरा शरीरम धावति पश्चात अस्थितम चेतः चेत दुष्यंत की उक्ति है। यह दुष्यंतस्य विकल्प शुद्धम अस्ति। अग्रे त्रयम् एतद् बृहत्त्रयां गण्यते। बृहत्त्रयी के अंतर्गत किरातार्जुनीय में सदीय चरितम और शिशुपाल वदात है। तो विकल्प ये आपका सही हो जाएगा। यत्रार्थः शब्दो वा तमर्थमुपसर्जनी कृतस्वार्थो व्यङ्क्तः काव्यविशेषो भवति। ध्वनिः भवति। विकल्प बी इति शुद्धम् अस्ति। शोभनं ध्वनि। अग्रिमः प्रश्नः 91तमः प्रश्नः भवति। करोतु प्रश्नम्। तर्कसंग्रहानुसारं कति द्रव्याणि। तर्कसंग्रहानुसारं कति द्रव्याणि। सप्त द्रव्याणि। एकवारं शृणोतु। यत्र अर्थः शब्दो वा तमर्थं क्षम्यतां तर्कसंग्रहानुसारेण 9 द्रव्याणि संपूर्णानि द्रव्याणि मया कथ्यन्ते। कृपया शृण्वन्तु। पृथ्वी जल तेज वायु आकाश काल दिक् आत्मा मन 9 द्रव्याणि तर्क संग्रहानुसार। सी इति विकल्पः शुद्धम्। अग्रे रत्नावल्यां द्वितीयाङ्कस्य नाम। रत्नावल्यां द्वितीयाङ्कस्य नाम कदलीगृहम् अस्ति। ज्ञातवती कदलीगृहम्। बी विकल्पः शुद्धमस्ति। कस्य काव्यं नारिकेलफलसंयुतम्। उपमा कालिदासस्य भारवे अर्थगौरवम्। दण्डिनः पदलालित्य माघे सन्ति त्रयोः। भारवे अर्थ गौरवम संस्कृत साहित्ये प्रसिद्धम अस्ति। भारवे काव्यकलां दृष्ट्वा श्रीमल्लिना सूर्येव समलिखत् नारिकेलफल संयुतं भुजो भारवे। वदतु किम् अभवत् अस्य उत्तरम्। भारवेः। चलामः। यस्य कथा रामायणाश्रिता नास्ति। यस्य कथा रामायणाश्रिता नास्ति। किरातार्जुनीयस्य कथा रामायणाश्रिता नास्ति। रघुवंशस्य भट्टिकाव्यस्य जानकीहरणस्य सम्यक रामायण की कथा है। जबकि किरातार्जुनीयम की जो कथा है वह महाभारत के वन पर्व से लिया गया, जिसमें वनेचर तथा द्रौपदी युधिष्ठिर तथा दुर्योधन की कथा। विकल्पः जी शुद्धं भवति। जयति जयति कस्य महाकाव्यस्य नामान्तरम्।
जय इति कस्य महाकाव्यस्य नामान्तरम्? महाभारतस्य जय इति महाभारतस्य महाकाव्यस्य नामान्तरं। महाभारतस्य प्रगतेः त्रीणि सोपानानि सन्ति। प्रारम्भे जय नाम्ना अस्य ख्यातिः आसीत्, तदास्मिन् 88 श्लोकाः आसन्। अनन्तरं भारत काव्य नाम्नाख्यास्य नाम्नः ख्यातिः जाता, तर्हि अत्र श्लोक संख्या आसीत् 24,000। अनन्ते च महाभारते लक्षश्लोकाः सन्ति। तर्हि अस्य उत्तरं ज्ञातवती बि इति शुद्धमस्ति। शिशुपालवध महाकाव्यस्य प्रथम सर्गस्य नाम किम्? नारद गुण कीर्तनम् इति शिशुपालवध महाकाव्यस्य प्रथम सर्गस्य नाम वर्तते। अग्रे किं नाम अविधा पुच्छभूता भवति? किं नाम, किन्तु तिष्ठतु एकवारं, तथापि अहम् एकवारं वक्तुम् इच्छामि शिशुपालवध विषये। शिशुपालवधे महाकाव्य यथा उत्तम अस्ति, देवर्षि नारद द्वारा शिशुपाल के पूर्व जन्मों का विवरण देते हैं, उसके अत्याचारों का उल्लेख, श्री कृष्ण से उसके संहार की प्रार्थना, युधिष्ठिर के राजसूय यज्ञ में श्री कृष्ण द्वारा उसका वध वर्णित है। प्रथम सर्ग का आरंभ देवर्षि नारद से होता है। श्री कृष्ण द्वारा नारद जी का सत्कार किया जाता है। नारद जी श्री कृष्ण से शिशुपाल के पूर्व जन्मों तथा अत्याचारों का वर्णन करते हैं तथा इंद्र द्वारा भेजे हुए संदेश को सुनाते हैं। शिशुपाल के यथार्थ श्री कृष्ण को प्रेरित करते हैं। यह जो आपने शिशुपाल वध वाला प्रश्न किया था, यह संख्या क्या है? 97 संख्या वर्तते खलु। तर्हि नारद गुण कीर्तनम्। द्वितीयः प्रश्नः 97तमः किं नाम अभिधा पुच्छ भूता इति। तर्हि व्यञ्जना इति अभिधा पुच्छ भूताः विकल्पः सी इति, विकल्पः ए इति शुद्धं वर्तते। सम्यक् वा? अग्रे चलामः। कस्मिन् पुराणे काशीखण्ड समुपलभ्यते? कस्मिन् पुराणे काशीखण्ड समुपलभ्यते? स्कंद पुराणे काशीखण्ड समुपलभ्यते, विकल्प डी इति शुद्धं वर्तते। याज्ञवल्क्य रूप मृत्युनुसारं स्मृत्यानुसारं वदतु, पुनः वदतु। याज्ञवल्क्य स्मृत्यनुसारं हम्म, रिक्तस्थानं पूरयत। स्मृत्योर्विरोधे नान्यस्तु बलवान अद्य व्यवहार था। स्मृत्योर्विरोधे न्यायस्तु बलवान् अद्य व्यवहारत। अर्थशास्त्रात् तु बलवत् इति स्थितिः। इति धर्मशास्त्रम् इति स्थितिः। स्मृत्योर्विरोधे न्यायस्तु बलवान व्यवहारः, अर्थशास्त्रात् तु बलवत् धर्मशास्त्रम् इति स्थितिः, विकल्प ए इति शुद्धं वर्तते। अन्तिमः प्रश्नः अस्ति, शतमः प्रश्नः, शततमः। याज्ञवल्क्यानुसारेण संबंधके ऋणे मासि मासि वृद्धिः भवति। याज्ञवल्क्यानुसारेण संबंधके ऋणे मासि मासि वृद्धिः भवति, 80 भागः वर्तते। अत्र विकल्पः बि शुद्धं वर्तते। शोभनं वा? एवं प्रकारेण 14 प्रैक्टिस शीट इति समाप्ति भवति अत्रैव। मित्रों, इस प्रकार से आज यह 14वां प्रैक्टिस सेट समाप्त हुआ। इसके बाद हम लेकर के आएंगे 15वां प्रैक्टिस सेट, जो यह अंतिम प्रैक्टिस सेट होगा। यदि आप इन 15 प्रैक्टिस सेटों को यदि आप प्रतिदिन देखते हैं, अभ्यास करते हैं, तो काफी आपको सहयोग मिलेगा परीक्षा में। आज के लिए इतना ही मित्राणि। नमः संस्कृताय। जयतु संस्कृतम जयतु भारतम। नमो नमः। वंदे संस्कृत मातरम, वंदे भारतम।